श्री किरातवाराही स्तोत्रम् विनियोगः। ओम अस्य श्री किरातवाराही स्तोत्र महामन्त्रस्य दुर्वासो भगवान् ऋषिः अनुष्टुप् छन्दः। श्री किरातवाराही मुद्रारूपिणी देवता हुं बीजं रं शक्ति क्लीं कीलकं मम सर्वशत्रुक्षयार्थं श्री किरातवाराही स्तोत्रं पाठे विनियोगः। उग्ररूपां महादेवीं शत्रुनाशन तत्परां क्रूरां किरातवाराहीं वन्देऽहं कार्यसिद्धये। स्वापहीना मदालस्यामप्रमत्तामतामसीं द्रष्ट्राकरालवदनां विकृतास्यां महारवाम् ऊर्ध्वकेशे मुक्रधरां सोमसूर्याग्निलोचनां लोचनाग्निस्फुलिङ्गाद्भिर्भस्मीकृत्वा जगत्त्रयं मोदयन्ती मत्तहासेर्मुहुर्मुहुः खड्गं च मुसलं चैव पाशं शोणितपात्रकं ददतीं पञ्चशाखैः स्वहि स्वर्णाभरणभूषितां गुञ्जामाला शङ्खमाला नानारत्नविभूषितां वैरीपत्नी कण्ठसूत्रोच्छेदनाक्षुररूपिणीं क्रोधोद्धतां प्रजाहन्ति चुरुकेव स्थितां सदा जितरम्भोरियुग्लां रिपुसंहारताण्डवीं रुद्रशक्तिं परां व्यक्तामीश्वरीं परदेवतां विभज्य कण्ठदष्ट्राभ्यां पिबन्तीमस्रजं नृपोः गोकण्ठमिव शार्दूलो गजकण्ठं यथा हरि कपोतायाश्च वाराही प्रत्यसनया रिपौ सर्वशत्रुं च शुष्यन्ति कम्पन्ति सर्वव्याधयः विधिविष्णुशिवेन्द्राद्या मृत्युभीतिपरायणाः एवं जगत्त्रयक्षोभकारकक्रोधसंयुतां साधकानां पुरास्थित्वा प्रवदन्तीं मुहुर्मुहुः प्रचरन्तीं भक्षयामि तपासाधकते रिपून् तेऽपि यां ब्रह्मजिह्वा शत्रुमारणतत्परां त्वगशृङ्गां समेदोऽस्ति मज्जाशुक्लानि सर्वदा भञ्छयन्तीं भक्तशत्रो चिरात् प्राणहारिणीम् एवं विधां महादेवीं याचेऽहं शत्रुपीडनं शत्रुनाशनरूपाणि कर्माणि कुरु पञ्चमे सर्वशत्रुविनाशार्थं त्वामहं शरणं गतः रसमादवस्यां शत्रूणां वाराहि कुरु नाशनं पातुमिच्छामि वाराहि देवी त्वं रिपुकर्मतः मारयासु महादेवी तत्कथां तेन कर्मणा आपदः शत्रुभूताय गृहोत्था राजकाश्चयाः नानाविधाश्च वाराहि स्तम्भयासु निरन्तरं शत्रुग्रामगृहान्ते सा राष्ट्राण्यपि च सर्वदा उच्चाटयासु वाराहि रक्वत् प्रमथासु तान् अमुकामुकसंज्ञाश्च शत्रूणां च परस्परं विद्वेषय महादेवी कुर्वन्तं मे प्रयोजनं यथा नमस्यन्ति रिपुवस्तथा विद्वेषणं कुरु यस्मिन् कालेर्पुस्तम्भं भक्षणाय समर्पितम् इदानीमेव वाराहि पुङ्क्ष्वेदं कालमृत्युवत् मां दृष्ट्वा ये जना नित्यं विद्वेषन्ति हसन्ति च दूषयन्ति च निदन्ति वाराह्ये तान् प्रमारये हन्तु ते मुसलः शत्रून् असनेः पतनादिव शत्रुदेहान् फलं तीक्ष्णं करोतु सकलीकृतान् हन्तु गात्राणि शत्रूणां दष्ट्रावाराहिते शुभे सिंहदंष्ट्रैः पादनखैर्हत्वा शत्रून् सुदुःसहान् पादैर्पीड्य शत्रूणां गात्राणि महिषो यथा तांस्ताडयन्ति शृङ्गाभ्यां पुंनाशय मेधुना
विमुक्तैर्बहुर्वाक्यैर्चिराक्षत्रूनाशनम् कुरु वश्यं कुरु वाराही भक्तवत्सले एतत् किरातवाराह्यं स्तोत्रमापन्निवारणम् मारकं सर्वशत्रूणां सर्वाभीष्टफलप्रदम् सन्ध्यं पठते यस्तु स्तोत्रोक्तफलमस्तु ते मुसलेनाथ शत्रूंश्च मारयन्ति स्मरन्ति ये तार्क्ष्यारुणां सुवर्णाभां जपेत्तेषां न संशयः अचिरादुस्तरं साध्यं हस्तेनाकृष्टदीयते एवं ध्यायेच्चपे देवी माकर्षणफलं लभेत् अश्वारूणां रक्तवर्णां रक्तवस्त्राद्यलङ्कृताम् एवं ध्यायेच्चपेत् देवीं जनवश्यमाप्नुयात् दष्ट्रादृतभुजां नित्यं प्राणवायुं प्रयच्छति दुर्वास्यां संस्मरेद्देवीं भूलाभं याति बुद्धिमान् सकलेष्ठार्थदा देवी साधकस्तत्र दुर्लभः इति श्रीकिरातवाराही स्तोत्रं सम्पूर्णम्।